ॐ ऐं क्लीं क्लीं चामुण्डायै विचे ॐ ऐं क्लीं क्लीं चामुण्डायै विचे ॐ ऐं क्लीं क्लीं चामुण्डायै विचे ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताय स्मदां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चन्द्ररूपिणे सुखायै सततं नमः कल्याणे प्रणतां वृद्धे सिद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूव्रतां लक्ष्म्यै शरवाणे ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यायै कृष्णायै धूम्रायै सततं नमः हरिसौम्यादिरौद्रायै नित्यातस्यै नमो नमः नमो जगत्प्रतिष्ठायै दिव्ये कृत्ये नमो नमः ॐ या देवी सर्वभूतेषु विष्णुमायै सविता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति सविता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु चेतनते विधेयते नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु शान्ति श्रद्धारूपेण संस्था शान्तिरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु वृत्तरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु तुष्टरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु भ्रान्तरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेष्व्या भूतेषु तस्मै वाग्देव्यै नमो नमः चित्ररूपेण कृतमेतत् व्याप्य स्थिता जगः नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः अर्थात्रै पूर्वं विष्टतन्त्र्या दासरं सेविता करोतु सा न शुभेतरेश्वरे शुभानि भद्राणि विहन्तु चापदः या साम्प्रतं च दैत्यस्थापितैरस्माभिः सा च सुरन्नमश्यते या च स्मृता दक्षिणमेव हन्तिना सर्वापदो भक्तिविनम्रमूर्तिभिः ॐ नमः चण्डिकायै